मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। गतकक्ष्यायां ध्रुवमपाये अपादानम् अपादाने पंचमी भीत्रार्थानां भयहेतुः पराजयरसोढः इति सूत्रचतुष्टयम् अधीतवन्तः। एकं वार्तिकमपि अधीतवन्तः, जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानम् इति। अद्य अपादानकारकस्यैव अपरः नियमः वारणार्थानाम् ईप्सितः इति। वारणार्थानाम् ईप्सितः प्रवृत्तिविघातः वारणं वारणार्थानां धातूनां प्रयोगे ईप्सितः अर्थः अपादानं स्यात्। यवेभ्यः गां वारयति ईप्सितः किं? यवेभ्यः गां वारयति क्षेत्रे इति वैयाकरणसिद्धान्तकौमुद्यां मूलः अंशः। वारणार्थानाम् ईप्सितः इति अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थे पादे सप्तविंशतितमम् अपादानकारकसंज्ञाविधायकम् एतत् सूत्रम्। वारणार्थानाम् ईप्सितः इति सूत्रे पदद्वयमस्ति। अत्र कारके इति तु अनुवर्तते एव, कारके इत्यधिकारे एव एतत् सूत्रमस्ति। अतः कारकसंज्ञाविधायकं तत्रापि ध्रुवमपाये अपादानम् इत्यतः सूत्रात् अपादानम् इत्यपि अनुवर्तते। तदा कारकम् अपादानं भवति इति पदद्वयम्। वारणार्थानां वारणम् इत्युक्ते किम्? वारणार्थानाम् इत्यत्र वारणं नाम किम् इति चेत् प्रवृत्तिविघातः। कश्चित् प्रवर्तते, तस्य निषेधः, तस्य विहननं यदि क्रियते तदेव वारणं भवति। वारणम् इत्युक्ते दूरीकरणम्, अवरोधः, निषेधः इत्यर्थः। वारणम् अर्थः येषां ते वारणार्थाः धातवः तेषां वारणार्थानां धातूनां प्रयोगे इत्यर्थः। ईप्सितः इत्युक्ते कर्तुरीप्सिततमं कर्म इत्यत्रापि ईप्सित इति वर्तते। सः एव अर्थः अस्मिन् सूत्रे अपि वर्तते। आप्तुम् इष्टः ईप्सितः, प्राप्तुम् इष्टः ईप्सितः इत्यर्थः। अत्र ईप्सितः इति संज्ञिवाचकं पदम्, अपादानम् इति संज्ञावाचकं पदम्। ध्रुवमपाये अपादानम् इति सूत्रात् अपादानम् इति अनुवर्तते। अतः एतत् अपादानसंज्ञाविधायकं सूत्रं भवति इत्यर्थः। सूत्रस्य कः आशयः इत्युक्ते वारणार्थकधातूनां प्रयोगे अभीष्टः अर्थः अपादानं स्यात् इत्यर्थः। अपादानं भवति। वारणार्थकधातूनामेव प्रयोगः स्यात्, तदा वारणे यः अभीष्टः पदार्थः तस्य अपादानं भवति इति तात्पर्यम्। ईप्सितः ईप्सिततमः इति अर्थद्वयमस्ति। ईप्सितः अस्ति चेत् अपादानं भवति,
ईप्सिततमः अस्ति चेत् कर्तुरीप्सितमं कर्म इति कर्म भवति इति भवद्भिः पठितमेव। उदाहरणं पश्यामः। अत्र आशयद्वयं वक्तुं शक्यते। उदाहरणे यवेभ्यो गां वारयति इति वर्तते। यवेभ्यः नाम यवक्षेत्रात् गां वारयति कश्चित्। सः कः इति चेत् एकं स्वीकुर्मः, गोस्वामी यवेभ्यः गां वारयति इति एकः अर्थः। अपरः अर्थः यवस्वामी यवेभ्यः गां वारयति इति द्वितीयः अर्थः, द्वितीयम् उदाहरणं नाम द्वितीयः आशयः इत्यर्थः। गोस्वामी यवेभ्यः गां वारयति इति वाक्यस्य यवस्वामी यवेभ्यः गां वारयति इति वाक्यस्य च कः भेदः इति चेत्, इदानीं गोस्वामी यवेभ्यः गां वारयति इत्यत्र यवाः सन्ति, नाम यवक्षेत्रं वर्तते, ऋषिक्षेत्रं वर्तते। तत्र गौः न प्रवर्तेत। गौः इदानीं प्रवर्तितु कामा वर्तते, प्रवर्तितुम् इच्छति, तत्र गन्तुम् इच्छति। तां गां गोस्वामी वारयति। तत्र यवक्षेत्रं स्वकीयं भवितुमर्हति, परकीयमपि भवितुमर्हति। गोस्वामी तावत् गां वारयति। यतोहि गौः यवक्षेत्रं प्रविश्य यवान् खादति चेत् तस्याः गोः उदरवेदना भवेत्, शरीरबाधा भवेत्, सा बाधा न भवेत् इति हेतोः गोस्वामी यवेभ्यः गां वारयति। तदा यवः नाम यवक्षेत्रं स्वकीयमपि भवितुमर्हति अथवा परकीयमपि भवितुमर्हति। परन्तु गोस्वामी गां वारयति इति तत्र आशयः प्रथमवाक्ये। द्वितीयवाक्ये यवस्वामी यवेभ्यः गां वारयति। अत्र गौः परकीया वर्तते, यवक्षेत्रं स्वकीयमस्ति। तत्र स्वकीये यवक्षेत्रे यदि गौः आगच्छति तर्हि यवान् खादित्वा गच्छति, यवान् नाशयति, यवक्षेत्रं नाशयति इति हेतोः यवस्वामी गां वारयति इति द्वितीयम् उदाहरणं, द्वितीयवाक्यस्य आशयः। प्रथमवाक्ये यवाः स्वकीयाः भवन्तु परकीयाः वा भवन्तु, गौः तावत् स्वकीया वर्तते, यतोहि गोस्वामी इति उक्तम्। द्वितीयवाक्ये गोस्वामी नास्ति, यवस्वामी वर्तते। तत्र काचित् गौः प्रवृत्ता यवक्षेत्रं प्रति, तां गां सः वारयति। अतः यवस्वामी यवेभ्यः गां वारयति इति द्वितीयं वाक्यमस्ति, तस्य आशयः। तदेव अत्र अधः लिखितं। यवाः परकीयाः, गौः स्वकीया, अथवा यवाः स्वकीयाः, गौः स्वकीया, अथवा यवाः स्वकीयाः, गौः परकीया। द्वितीयवाक्ये यवाः स्वकीयाः सन्ति, गौः परकीया वर्तते। एवं रूपेण तत्र आशयत्रयं वाक्यद्वयेन आयाति। किमपि वा वाक्यं भवतु, तत्र अस्माकं कृते किम् आवश्यकम् इति चेत् वारणार्थानाम् ईप्सितः। तत्र गौः परकीया भवतु स्वकीया भवतु, यवक्षेत्रं स्वकीयं भवतु परकीयं भवतु, परन्तु वारणे ईप्सितः अर्थः यवः एव भवति। वारणार्थकधातूनां प्रयोगे ईप्सितः अर्थः अपादानं स्यादिति सूत्रस्य आशयः अस्ति। अत्र वारयति इति वारणार्थकधातोः प्रयोगो वर्तते। यवेभ्यः
इत्यत्र यवाः स्वकीयाः वा भवन्तु परकीयाः वा भवन्तु तस्मात् गौः वारणीया वर्तते। अतः वारणक्रियायां यवाः ईप्सिताः सन्ति, प्राप्तुम् इष्टाः सन्ति, यतोहि यवाः रक्षणीयाः सन्ति। गोतः गोः यवाः रक्षणीयाः सन्ति, अतः यवेभ्यः नाम यवशब्दात् अपादानसंज्ञा भवति, यतोहि अभीष्टः अर्थः गां वारयति इत्यत्र अभीष्टः अर्थः यवः एव भवति। अभीष्टतमः ईप्सिततमः अर्थः भवति गौः। अतः गोशब्दस्य कर्तुरीप्सिततमं कर्म इति कर्मसंज्ञा भवति। ईप्सितत्वात् यवानाम् अपादानसंज्ञा भवति, अपादाने पंचमी भवति। अतः यवेभ्यः गां वारयति, गोस्वामी यवेभ्यः गां वारयति, अथवा यवस्वामी यवेभ्यः गां वारयति इति उभयत्रापि अनेन सूत्रेण वारणार्थकधातोः प्रयोगे ईप्सितः वर्तते यवः। अतः तस्मात् शब्दात् अपादानसंज्ञा भवति पंचमी च इति आशयः। उदाहरणानि अन्यानि कानिचित् अवलोकयामः। गोस्वामी यवेभ्यः गां निवर्तयति, वारणार्थकधातूनां प्रयोगे इति उक्तम्। अत्र निवर्तयति इत्यपि वारणार्थकधातुरेव। आरक्षकः सभागृहात् दुष्टान् निवारयति, दूरीकरोति इति तात्पर्यम्, निष्कासयति इति वा। माता अग्नेः माणवकं वारयति, अग्निं प्रवर्तितु कामः तत्र माणवकः तं वारयति इत्यर्थः। पिता कर्दमात् वारयति पुत्रम्। अत्रापि वारणक्रियायां कर्दमः ईप्सितः, कर्दमः इत्युक्ते पङ्कः कीचड्, तस्मात् पुत्रं वारयति इति। एवं एषु उदाहरणेषु वारणार्थकधातूनां प्रयोगो वर्तते। अतः यवादि शब्देभ्यः अपादानसंज्ञायां पंचमी भवति, पंचमी जाता इति तात्पर्यम्। इदानीं मूले यवे ईप्सितः किं यवेभ्यः भवतः ध्वनिः अतीव क्षीणः अस्ति। श्रूयते? अधुना अपि क्षीणः अस्ति। सर्वेभ्यः एवमेव श्रूयते वा? नास्ति। न महोदय, सम्यक् श्रूयते। सम्यक् श्रूयते। नेटवर्क् समस्या स्यात्, पश्यतु। इदानीं दलप्रयोजनं वर्तते। ईप्सितः किम् इति मूले पृष्टम्। अत्र पश्यन्तु, ईप्सितः किं यवेभ्यः गां वारयति क्षेत्रे इति सूत्रे ईप्सितः इति पदमस्ति, तस्य किं प्रयोजनम् इति पृष्टम्। तर्हि उत्तरमस्ति यवेभ्यः गां वारयति क्षेत्रे। ईप्सितः इति पदं नास्ति चेत् कस्यापि अपादानसंज्ञा भवितुम् अर्हति। प्रकृते क्षेत्रे इति पदस्यापि, क्षेत्रपदस्यापि, क्षेत्रशब्दस्यापि अपादानसंज्ञा स्यात्। क्षेत्रशब्दस्य अपादानसंज्ञा न भवेत्, तदर्थम् ईप्सितः इति उक्तम्। वारणक्रियायाम् ईप्सितः अर्थः यवः एव, यतोहि तस्मादेव खलु गां वारयति।
अथवा गोदः यवानेव खलु रक्षति, अतः यवक्षेत्रात् गां वारयति इत्यत्र क्षेत्रे इत्यत्र ईप्सिताः तावत् यवाः एव, न तु क्षेत्रम्। अतः क्षेत्रशब्दस्य अपादानसंज्ञा वारणार्थम् ईप्सितः इति उक्तम्। ईप्सितः इति पदं नास्ति चेत् अस्मिन् वाक्ये वारयति इति वारणार्थकधातोः प्रयोगः अस्ति। यथा यवशब्दस्य अपादानसंज्ञा भवति तथा क्षेत्रशब्दस्यापि अपादानसंज्ञा स्यात्, तद्वारणार्थमेव ईप्सितः इति उक्तम्। गाम् इत्यत्र गोशब्दस्य तावत् अपादानत्वं न भवति, यतोहि अपादानकारकं बाधित्वा तत्र कर्मकारकमेव भवति, यतोहि ईप्सिततमत्वं तत्र विशिष्य वर्तते। अतः गां वारयति इत्यत्र गोशब्दस्य तावत् अपादानत्वं नास्त्येव, परन्तु ईप्सितः इति नास्ति चेत् क्षेत्रशब्दस्यापि, यतोहि क्षेत्रे एव खलु यवाः भवन्ति, कृषिक्षेत्रे एव यवाः भवन्ति, तर्हि तत्र क्षेत्रशब्दस्यापि अपादानत्वं स्यात्, तद्वारणार्थमेव ईप्सितः इति पदमुक्तम् इति आशयः। एवञ्च वारणार्थानाम् ईप्सितः इति सूत्रे वारणार्थकधातूनां प्रयोगः भवेत्। तत्र ईप्सितः, वारणे ईप्सितः यः पदार्थः तस्य अपादानसंज्ञा भवति, अपादाने पंचमी, अनुक्ते अपादाने पंचमी स्यात्। अतः यवेभ्यः गां वारयति, गोस्वामी इति वा भवतु यवस्वामी इति वा भवतु, तत्र यवशब्दस्य अपादानसंज्ञा भवति, अपादाने पंचमी विभक्तिर्भवति इति तात्पर्यम्। अत्र कापि जिज्ञासा अस्ति चेत् प्रष्टुं शक्नुवन्ति। महोदय, वारयति माने किमर्थम्? वारणार्थकधातूनां प्रयोगः भवेत् खलु। वारणार्थानाम् ईप्सितः इत्येव सूत्रम्। वारयति, निवारयति, निवर्तयति, दूरीकरोति, अवरोधयति, एतादृश धातूनां प्रयोगे एव एतत् सूत्रं प्रवर्तते। वारयति मीन्स किं? क्रीणाति मे बी, गच्छति, निषेधयति, वारयति, हटाता है, दूरीकरोति, निराकरोति, दूरीकरोति, निवारयति, निवारणं करोति इत्यर्थः। धन्यवादः। इदानीं गौः यवक्षेत्रं प्रति प्रवर्तितु कामा वर्तते, प्रवर्तितुम् इच्छति, आगन्तुम् इच्छति, प्रवेष्टुम् इच्छति, तर्हि तत्र गोस्वामी वा यवस्वामी वा ताम गां वारयति। यवक्षेत्र में आने वाली गाय को हटाता है गोस्वामी या यवस्वामी। वाक्यस्य अर्थः। अवगतम्? तत्र निवारयति इति अस्य सूत्रस्य उदाहरणमेकं श्लोके अवलोकयितुं शक्नुमः। पापान् निवारयति योजयते हिताय, गुह्यं निगूहति गुणान् प्रकटीकरोति, आपद्गतञ्च न जहाति ददाति काले, सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। सन्मित्रलक्षणं कः? उत्तमं मित्रम्, उत्तमः सुहृत्, फ्रेंड, उत्तमः फ्रेंड कः?
इति चेत् यः पापात् निवारयति, पापात् निवारयति, पाप से मित्र को हटाता है, पाप कर्म करणात् यः रक्षति निवारयति पापकर्मणः दूरीकरोति सः एव उत्तमं मित्रम् इति। अतः पापान् निवारयति इत्यत्र वारणार्थकधातोः प्रयोगः अस्ति। पापम् इति निवारणक्रियायाम् अभीप्सितः ईप्सितः पदार्थः, अतः तस्मात् निवारयति, पापात् पापकर्मणः निवारयति इति पापशब्दस्य अनेन सूत्रेण वारणार्थानामीप्सितः इति सूत्रेण अपादानसंज्ञा भवति, अपादाने पंचमी भवति, अतः पापात् निवारयति। अग्रे योजयते हिताय इत्यादि वर्तते, तद् मित्रस्य तत्र लक्षणानि, मित्रम् इत्युक्ते कथं भवेत्, सन्मित्रं कथं भवेत् इत्यस्य आशयं प्रकटयति अयं श्लोकः। अत्र किमपि प्रष्टव्यमस्ति वा? वारणार्थानाम् ईप्सितः इति पापात् निवारयति इति वाक्ये ईप्सितम् इति अहं कथं वदामः? पापं निवारणक्रियायां तत् अभीष्टमेव खलु। किं निवारयितुम् इच्छति सः? पापं तु न इच्छति सः, पापं न इच्छति, अतः एव खलु तस्मात् निवारयति। पापकर्मणः नाम एकैकस्मिन् सन्दर्भे एकैकम् ईप्सितं भवति। इदानीं यवक्षेत्रे यवः ईप्सितः, तस्मिन् उदाहरणे, अस्मिन् उदाहरणे पापम् ईप्सितं। पापम् ईप्सितम् इत्यस्य कः अर्थः? निवारणक्रियायां। पापम् ईप्सितं नाम पापं पापात् निवारयति खलु, दूरीकरोति। पापं कर्तुं न प्रेरयति, पापं कर्तुं न इच्छति। मित्रम् इत्युक्ते पापं न करणीयं, पापकर्म मित्रेण न करणीयम् इत्येव सः इच्छति। अतः एव तस्मात् दूरीकरोति, मास्तु पापं मा करोतु इति। तस्मात् कार्यात्, तस्मात् पापकर्मणः सः यः उत्तमं मित्रं वर्तते सः निवारयति। गुड फ्रेंड यः वर्तते सः मित्रं पापकर्मणः नाम यत्किमपि व्यसनं करोति, अनिष्टं कर्म करोति अथवा कर्तुं प्रयतते, तादृशं मित्रं यः उत्तमं मित्रं वर्तते, यः उत्तमः सखा वर्तते, सः तस्मात् कर्मणः दूरीकरोति। तस्मिन् सन्दर्भे दूरीकरणे ईप्सितं किं? पापं खलु। आम्। सो अतः यत्र ईप्सिततम अस्ति चेत् अस्ति चेत् ईप्सिततममपि भवेत् वा? ईप्सिततमं तु मित्रमस्ति। मित्रं। सो यत्र ईप्सिततम तमम् अस्ति तत्र ईप्सिततमं भवेत् एव। अवश्यं भवति। यतोहि निवारयति इत्युक्ते कं निवारयति इति प्रश्नः भवत्येव। तदेव अत्र ईप्सिततमं भवति। ईप्सिततमम् अस्ति चेत् कर्तुरीप्सिततमं कर्म इति कर्मसंज्ञा भवति, कर्मणि द्वितीया। अतः सन्मित्रं मित्रं पापात् निवारयति इति वाक्यं। यः उत्तमः सखा वर्तते सः स्वकीयम् अन्यत् मित्रं नाम स्वकीयं सखायं पापकर्मणः निवारयति इत्यर्थः। तर्हि सन्मित्रं पापात् मित्रं निवारयति इति तद्वाक्यं। तर्हि कर्तुरीप्सितमं कर्म कर्मणि द्वितीया इति निवारयति इति प्रयोगे सर्वत्र भवति। यथा इदानीं यवेभ्यः गां वारयति इति उक्तं, तत्र गाम् इति कर्तुरीप्सितमं कर्म कर्मणि द्वितीया अस्ति। तद्वत् अत्र न दत्तं तावदेव, परन्तु मित्रं तु अस्ति एव खलु। सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः इति कथने सन्मित्रं पापात् कं निवारयति इत्युक्ते स्वकीयमित्रम्। अतः एव खलु मित्रमिति उच्यते। फ्रेंड इत्युक्ते
अन्यः भवेदेव। फ्रेंड इति एकः एव कथं भवति, द्वौ भवेताम्। तत्र उत्तमं मित्रं कः, उत्तममित्रस्य लक्षणं किम् इत्युक्ते एतदस्ति, यः उत्तमकर्मणि योजयति, पापकर्मणः निवारयति, गोपनीयं रक्षति, उत्तमगुणान् समाजस्य पुरतः प्रकटीकरोति, आपद्गतं नाम आपत्काले यः न त्यजति, समये आवश्यकतानुसारं यः अवश्यं ददाति, यदावश्यकं तद् ददाति, तादृशः एव उत्तमसखा, उत्तमसखः अथवा उत्तमं मित्रम् इति कथ्यते। सन्तः सज्जनाः एतदेव उत्तममित्रस्य लक्षणम् इति कथयन्ति इति तात्पर्यम्। तत्र सन्मित्रं मित्रं निवारयति, कस्मात् निवारयति, पापात्, पुण्यात् न। पुण्यात् निवारयति इत्युक्ते पुण्यकर्म कर्तुमेव न त्यजति इति तात्पर्यं भवति। अतः पापात् निवारयति इति तात्पर्यम्। अवगतं वा? आम् अवगतं महोदय। अतः सकर्मक धातुः एव भवेत्, अकर्मकः न सकर्मकः एव भवति। अस्तु। निवारयति, वारणम् इत्युक्ते अवश्यं तत्र कर्म भवति, शब्दशक्ति स्वभावः। यतो हि लोके तथैव भवति, पठति इत्युक्ते किं पठति इत्येव भवति खलु, तद्वत्। द्विकर्मक धातु अवश्यं न, तथा नास्ति, तथा कोऽपि नियमः नास्ति। द्विकर्मकः भवेत्, सकर्म नाम एककर्मकः भवेत् इति कोऽपि तथा निर्बन्धः नास्ति। वारणार्थकधातूनां प्रयोगो भवेत् तावदेव। द्विकर्मकविषये अत्र निर्बन्धः नास्ति। ओके, अग्रे अंतर्धौ येनादर्शनमिच्छति। अंतर्धौ येनादर्शनमिच्छति 28तमं सूत्रं। ततः अग्रिमम् एव सूत्रमस्ति एतत् अष्टाध्याय्याम्। अंतर्धौ येन अदर्शनम् इच्छति। महोदय गतसूत्रे अहं न अवगतं। किमर्थं चेत् गोस्वामी यवेभ्यो गां वारयति, अत्र यवः गोस्वामिना इच्छति, गा अहं वदामि, पुनरेकवारं वदामि। गव्या एव इच्छति। पापात् मित्रं वारयति, अत्र पापः पापकर्म न इच्छति, कर्ता न इच्छति। वारण क्रिया यः करोति सः न इच्छति। सत्यं। किन्तु गोस्वामी एवेभ्यो गां वारयति, अत्र तद्वाक्ये कर्ता गोस्वामी यवः इच्छति, गामपि सत्यम् इच्छति। सो सत्यं न, अत्रैव आशयद्वयमस्ति। अतः एव इदानीम् एकम् एवमस्ति, पापात् निवारयति इत्यत्र तु एकः एव आशयः, तत्र एवम् आशयद्वयं वा त्रयं वा नास्ति। अत्र यवेभ्यः, केवलं यवेभ्यः गां वारयति इत्यत्र तत्र बालमनोरमादि व्याख्यानेषु अपि एवं भिन्नभिन्न अर्थाः लिखिताः। गोस्वामी यवेभ्यः गां वारयति इति प्रथमं यद्वाक्यमस्ति, तत्र गौः गोस्वामिनः एव अस्ति। अतः सः यवक्षेत्रात् गां वारयति। किमर्थम् इत्युक्ते, यदि गौः यवान् खादति चेत् गोः उदरबाधा भवेत्। गौः तु न जानाति यवान् खादामि चेत् उदरबाधा भवति वा न वा। तत्र ग्रासः दृश्यते,
तर्हि खादितुम् इच्छति तावदेव। ग्रीन् तत्र ग्रासः दृश्यते तर्हि खादितुम् इच्छति, सा न जानाति। परन्तु गोस्वामी जानाति, यदि गौः यवान् खादति चेत् गोः उदरबाधा भवति इति सः किं करोति इत्युक्ते या गौः यवक्षेत्रम् इदानीं प्रवर्तितुम् इच्छति तां तस्मात् निवारणं करोति, दूरीकरोति, वारयति। तदा तत् सन्दर्भे यवक्षेत्रं यवः गोस्वामी अपि न इच्छति। न यवक्षेत्रं स्वकीयमपि भवितुमर्हति, परकीयमपि। परकीयं चेत् कदाचित् दण्डयेत्, यवस्वामी यः अन्यः भवति खलु तदा। यदि यवक्षेत्रं स्वकीयं नास्ति चेत् अन्यदीयं भवति। तत्र प्रथमवाक्ये आशयः कः इत्युक्ते गोः उदरबाधा न भवेत्। यवक्षेत्रं प्रविशति चेत् गोः उदरबाधा भवेत् इति तत्र इच्छति सः। अतः वारणक्रियायाम् ईप्सितः अर्थः यवः एव। यथा तत्र पापम् ईप्सितमेव, पापं कर्तुं न, पापात् वारणार्थमेव। अत्रापि अत एव अत्र आशयद्वयमस्ति। यदि स्वकीयः यवः चेत् वारणेपि ईप्सितः, वारणाभावेपि ईप्सित एव, यतोहि स्वकीयं खलु, यवक्षेत्रं स्वकीयमस्ति। परन्तु आशयः कः इत्युक्ते गोः उदरबाधा न भवेत्। यवक्षेत्रं स्वकीयं वा भवतु परकीयं वा भवतु, गोः उदरबाधा भवेदिति तत्र आशयः। प्रथमवाक्ये गोस्वामी यवेभ्यः गां वारयति इति अर्थे इति वाक्ये तत्र यवाः इति स्वकीयाः वा भवितुमर्हन्ति, परकीयाः वा। परन्तु गोः वारणं कर्तव्यं। किमर्थम् इत्युक्ते गोस्वामी अस्ति सः, यवापेक्षया तस्य गोः विषये चिन्ता अस्ति। यतोहि गोः उदरबाधा भवेत्। अतः यवाः स्वकीयाः भवन्ति चेदपि गां वारयति, यवाः परकीयाः भवन्ति चेदपि गां वारयति। अवगतं? प्रथमवाक्यस्य आशयः अवगतः? इदानीं द्वितीयवाक्यमस्ति। यवस्वामी यवेभ्यः गां वारयति इति द्वितीयं वाक्यम्। अत्र तु गौः स्वकीया नास्ति, परन्तु यवाः स्वकीयाः सन्ति। अरे यवान् खादति गौः चेत् मम यवाः नष्टाः भवन्ति, यवक्षेत्रं नष्टं भवति। तर्हि सा गां दूरीकरोति। तर्हि वारणे तत्र गौः अभीष्टा एव। गोः उदरबाधा भवति वा न वा इति तस्य चिन्ता नास्ति, परन्तु स्वकीये यवक्षेत्रं रक्षितं भवेत्। तर्हि तत्रापि यवाः ईप्सिताः एव। तत्र गोः चिन्ता नास्ति, परन्तु वारणक्रियायाम् ईप्सिततमं गौः एव भवति तस्मिन्नपि वाक्ये। वाक्यद्वयेपि वारयति वारयति इति समानमस्ति। वारणम् इत्युक्ते किं, कस्य वारणं? गोः वारणं। किमर्थं वारणम् इति चेत् प्रथमवाक्ये गोः उदरबाधा न भवेदिति, द्वितीयवाक्ये मम यवक्षेत्रमस्ति तस्य नाशो न भवेदिति। एवं रूपेण वाक्यद्वयेपि आशयः भिन्नः अस्ति। परन्तु गां वारयति इत्यत्र गाम् इति कर्तुरीप्सितं कर्म एव, यवेभ्यः यवेभ्यः इति तत्र ईप्सितः अपादानमेव। आशयः भिन्नः अस्ति, परन्तु उभयत्रापि ईप्सितः एव। अतः यवस्वामी इति चेत् यवाः ईप्सिताः एव। कः वा इच्छति मम यवक्षेत्रं नश्येदिति? तत्र तु यवाः परकीयाः भवन्ति चेत् यवक्षेत्रं नश्यतु इति सः प्रथमवाक्ये वक्तुं न शक्नोति, यतोहि गौः खादति चेत् गोः उदरबाधा भवति। अतः तत्र गोस्वामिनः गोः चिन्ता वर्तते, यवस्वामिनः यवानां चिन्ता वर्तते। अतः उभयत्रापि वारणक्रियायां यवानाम् ईप्सितत्वमस्ति, गोः ईप्सिततमत्वमस्ति उभयत्रापि। अतः ईप्सिततमत्वं कर्म, ईप्सितत्वम् अपादानत्वम्।
अपादाने पञ्चमी। अतः वाक्यत्रयं तत्र लिखितम् अधः। यवाः प्रथमवाक्ये यवाः परकीयाः वा भवन्तु अथवा तत्र सेकेंड नंबर पॉइंट यवाः स्वकीयाः वा भवन्तु, परन्तु गौः स्वकीया, गौः स्वकीया अस्ति, यतोहि गौः उदरबाधा भवेत् इति चिन्ता। द्वितीयवाक्ये यवस्वामी यवेभ्यः गवां वारयति इत्यत्र थर्ड पॉइंट यवाः तत्र स्वकीयाः, गौः परकीया अस्ति, यवस्वामी खलु सा गोस्वामी नास्ति, अतः यवस्वामी यवेभ्यः गां वारयति इति। तत्र गौः परकीया अस्ति, प्राप्तुं तत्र क्षेत्रं प्रति प्रविशति तदा गाम् एव प्रवर्तुं शक्यते, यवः प्रवर्तुं न शक्यते, यवः अत्र एव तिष्ठति। सत्यम्। अत्र कथमस्ति स्थितिः, अत्र ध्रुवमपाय अपादानम् इति न भवति, यतोहि ध्रुवमपाय अपादानम् इत्यत्र वृक्षात् पर्णं पतति इति वृक्षात् संयोगपूर्वकः विभागः अस्ति। अत्र कथमस्ति विभागतः संयोगः, यतोहि गौः इदानीं यवक्षेत्रं प्रति आगच्छन्ती वर्तते, तर्हि विभागात् संयोगः अत्र वर्तते, अतः विपरीतं। ध्रुवमपाये इत्यत्र संयोगपूर्वकः विभागः, अत्र विभागपूर्वकः संयोगः। संयोगः न भवेत् इति इच्छा, तत्र विभागः भवेत् इति इच्छा, अतः भेदः अस्ति। वारणार्थः ईप्सितः इत्यत्र विभागस्य नाम अपादानस्य, ध्रुवमपाये अपादानम् इत्यत्र अपादानस्य च अयमेव भेदः। अत्र संयोगपूर्वकः विभागः, अत्र विभागपूर्वकः संयोगः, उभयत्रापि विभागः अस्ति एव। अतः एव सूत्रं पृथक् अत्र निर्मितमस्ति, वारणार्थानाम् ईप्सितः इति। धन्यवादः महोदय। अवगतं वा? महोदय, तृतीयवाक्ये पापात् मित्रं वारे क्रियापदं निवारयति, पापात् निवारयति इति क्रियापदम्। अत्र निवारयति इत्युक्ते मित्रं निवारयति। तत्र ईप्सिततमं पापं नास्ति इति कथं न निवारणक्रियायां यथा इदानीं पश्यतु, तत्र गां वारयति इत्यत्र यवाः ईप्सिततमाः न, गौः एव, यतोहि गौः एव उद्दिष्टा अस्ति वारणक्रियायां, तत्र गौः एव प्रवर्तते, न तु यवाः। भवता एव उक्तं खलु यवाः न प्रवर्तन्ते, गौः एव प्रवर्तते, अतः क्रिया द्रष्टव्या। तत्र निवारयति अथवा वारयति इति क्रिया वर्तते, क्रियापदमस्ति। तर्हि वारयति इत्युक्ते किं वारयति, यवं वारयति वा अथवा गां वारयति वा इति चेत् गां वारयति। अरे वारणं किमर्थं वारयति इति चेत् गौः यवक्षेत्रं प्रति इदानीं प्रवर्तितुम् इच्छति, अतः तस्मात् वारयति इति। तथैव अत्रापि पापात् निवारयति इत्यत्रापि यः उत्तमः सखा वर्तते, फ्रेंड वर्तते, सः स्वकीयं मित्रं नाम यः फ्रेंड वर्तते अपरः, फ्रेंड इत्युक्ते द्वौ भवेतां खलु, यः उत्तमः सखा वर्तते, उत्तमः सुहृद् वर्तते, उत्तमं मित्रं वर्तते, तस्य कार्यं किं? यः स्वकीयं मित्रमस्ति सः पापकर्म न कुर्यात्। तर्हि पापकर्म निवारयति वा पापकर्म कार्यात् मित्रं निवारयति वा? मित्रं निवारयति, यतोहि सः पापकर्म कर्तुं प्रवर्तते मित्रं। तर्हि पापकर्म मा करोतु इति तं निवारयति, न तु पापं। पापं न निवारयति, पापात् तं निवारयति। यथा यवेभ्यः गां निवारयति, तद्वत् यः गुड फ्रेंड वर्तते सः स्वकीयं मित्रं पापकर्मणः निवारयति, पापकार्यात् निवारयति। अतः पापं निवारयति इति न अस्मिन् सन्दर्भे, पापकर्मणः इत्युक्ते पंचमी
पापकर्मणः, पापकर्मात् इति तु न भवति, अतः पापकर्मणः नाम पापकार्यात् मित्रं निवारयति इति ईप्सिततमं यद्वर्तते तद् मित्रमेव, न तु पापं। पापम् ईप्सितं, यतोहि निवारणक्रियायां पापम् ईप्सितं, ईप्सिततमं तावत् मित्रं, यतोहि अत्यन्तम् ईप्सितं मित्रमेव खलु वारणक्रियायां, तमेव वारयति खलु। अतः निवारयति इति क्रियायां मित्रमिति ईप्सिततमम्, अतः मित्रं निवारयति इति कर्मणि द्वितीया। मित्रं किमर्थं निवारयति, कारणं किम् इति पृष्टे सति सः पापकर्म कर्तुं प्रवर्तितुम् इच्छति वा, तस्मिन् सन्दर्भे तस्मात् कार्यात् निवारयति इति पाप शब्दः अथवा पापार्थः ईप्सितः, न तु ईप्सिततमः। ईप्सिततमस्तावत् अन्यदेकम् उदाहरणं वदामि, अग्रे एव अस्ति, इतोपि प्रायशः पूर्वमेव उक्तवान्। अत्र पश्यन्तु, माता अग्नेः माणवकं वारयति, अत्र स्पष्टता भवेत् भवताम्। माणवकः इत्युक्ते बालकः, अग्निः वर्तते, बालकः वर्तते। अत्र वदन्तु ईप्सिततमः कः, अग्निः वा माणवकः वा? माणवकः, बालकः एव खलु, यतोहि अग्निः तत्र वर्तते, अग्निं प्रति बालकः इदानीं प्रवर्तितुम् इच्छति, यतोहि बालकः न जानाति अग्निः तं दहेत्, दाहं कुर्यादिति सः न जानाति। अतः बालकः अग्निं प्रति प्रवेष्टुम् इच्छति, तथैव आगच्छन् वर्तते। तर्हि माता दृष्टवती, तर्हि अग्निं प्रविशति चेत् दाहः भवति, तस्य नाशः भवेत्। तर्हि अग्निं निवारयति वा माणवकं निवारयति? माणवकं निवारयति, माणवकम् उत्थाप्य नयति। तर्हि माणवकं वारयति इति प्रकृतवाक्ये। कदाचित् अग्निमपि नाम जलादिकं संस्थाप्य दूरीकर्तुं शक्नोति, सः अपरः विषयः, परन्तु अस्मिन् वाक्ये वारणम् इति वारयति क्रियापदस्य प्रयोगे ईप्सिततमः माणवकः एव, न तु अग्निः। अग्निः ईप्सितः, यतोहि तस्मादेव खलु वारयति। अग्निः नास्ति चेत् तस्मात् सः वारयति। वारयति इति क्रियायाः सामर्थ्यं तदेव। वारयति इति वदति चेत् प्रवृत्तिविघातः इति वारणम् इति लिखितं पूर्वं। प्रवर्तते तस्य विहननं। कुत्र प्रवर्तते? अग्निं प्रति प्रवर्तते, तर्हि विहननं क्रियते, तस्मात् दूरीकरणं क्रियते, निवारणं क्रियते इति। अग्निः इति वारणक्रियायाम् ईप्सितः अस्मिन् वाक्ये। अरे अग्निः किमर्थम् ईप्सितः, अग्निः मास्तु इति चेत् अस्मिन् वाक्ये नाम वारयति इति क्रियापदस्य प्रयोगे अग्निः इति ईप्सितः भवति। यतोहि वारणं कस्मात् वारणं क्रियते इति अवश्यं प्रश्नः भवति, तस्य उत्तरं तु दातव्यं। तर्हि अग्निः अग्नेः इति अवश्यं दातव्यं भवति। उपरि अपि दुष्टान् निवारयति इति कस्मात् निवारयति, दुष्टान् किमर्थं निवारयति इत्यादि प्रश्नानाम् उत्तरं दातव्यं भवति। सभागृहात् इति, एवमेव यवेभ्यः इति, कर्दमाद् इति भिन्नभिन्नवाक्यानि भवन्ति। वारणार्थकधातूनां प्रयोगे एकम् ईप्सिततमं भवति, अपरम् ईप्सितं भवति। ईप्सिततमस्य कर्मसंज्ञा उक्ता, ईप्सितस्य अपादानसंज्ञा उक्ता। अतः अपादाने पंचमी, कर्मणि द्वितीया। अवगतं वा? धन्यवादः। अग्रे अंतर्धौ येनादर्शनमिच्छति इति सूत्रम्। व्यवधाने सति यत्कर्तृकस्य आत्मनः दर्शनस्य अभावम् इच्छति तदपादानं स्यात्। मातुः
निलीयते कृष्णः अंतर्धौ किं चोरान् न दिदृक्षते इच्छति ग्रहणं किम् अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात् देवदत्तात् यज्ञदत्तः निलीयते इति मूलमस्ति। तत्र एकं चित्रं दर्शयामि तदा ज्ञातुं शक्नुवन्ति। अत्र पश्यन्तु, कृष्णः मातुः निलीयते इति वाक्यं। कृष्ण माँ से खुद को छिपाता है इति तात्पर्यम्। अत्र माता पश्यन्ती वर्तते कृष्णः कुत्र अस्ति इति, यतोहि नवनीतचोरः सम्पूर्णं नवनीतं खादितवान्, तर्हि चोरः कुत्र अस्ति इति माता अन्विष्यन्ती गच्छन्ती वर्तते। कृष्णः स्तम्भस्य पृष्ठभागे वर्तते। माता द्रष्टुं न शक्नोति सः कुत्र अस्ति कृष्णः इति। अत्र स्तम्भः इति व्यवधानं, डिस्टर्बेन्स्, तत् मध्ये व्यवधानम् अस्ति। व्यवधानम् इत्युक्ते तत्र स्तम्भः, यतोहि कोऽपि द्रष्टुं न शक्नोति। कृष्णः अपि मातरं द्रष्टुं न शक्नोति, माता अपि कृष्णं द्रष्टुं न शक्नोति। तत्र निलीयते कः इत्युक्ते कृष्णः। निलीयते इत्युक्ते छिपाता है। किमर्थं? सः चौर्यं कृतवान्, नवनीत मखन् चोर, अतः नवनीत चौर्यं कृतवान् अस्ति, अतः सः निलीयते। निलीयते कस्मात्, किमर्थं निलीयते इति चेत्, यदि माता पश्यति तर्हि अवश्यं पश्यन्तु दण्डं स्वीकृत्य एव आगच्छन्ती वर्तते, तर्हि अवश्यं ताडयेत् इति तस्य भयमस्ति। अतः स्तम्भस्य पृष्ठभागे सः निलीयते इति स्थितिः। अत्र कृष्णः किम् इच्छति इत्युक्ते अंतर्धौ येन अदर्शनम् इच्छति। नाम माता मां न पश्येत् इति हेतोः सः स्तम्भस्य पृष्ठभागे स्थितः। सः जानाति अत्र इदानीं माता आगच्छन्ती वर्तते, माम् अवश्यं पश्यति वा ताडयति इति सः चिन्तयति। अतः चिन्तयन् सः स्तम्भस्य पृष्ठभागे निलीनः, पृष्ठभागे वर्तते। परन्तु माता इदानीं न पश्यति, यतोहि सः कुत्र निलीनः इति न जानाति, कुत्र गुप्तः कृष्णः इति न जानाति। अतः कृष्णः माता मां न पश्येत् इति इच्छति, मातुः अदर्शनम् इच्छति। यत्कर्तृकस्य अदर्शनम् इच्छति तस्य अपादानसंज्ञा भवति। व्यवधानं भवेत्, मध्ये भित्तिः वा स्तम्भः वा जवनिका वा किमपि व्यवधानं स्यात्, मध्ये अवरोधः स्यात्, तदा यः कर्ता वर्तते, उदाहरणार्थं प्रकृतवाक्ये कृष्णः, सः यत्कर्तृकस्य आत्मनः अदर्शनम् इच्छति। यत्कर्तृकस्य इत्युक्ते मातृकर्तृकस्य आत्मनः अभावम्, आत्मनः अदर्शनं। नाम मातृकर्तृकं दर्शनं न इच्छति कृष्णः इति तात्पर्यम्। अत्र माता मां न पश्येत् इति वाक्ये माता इति कर्तृपदम्। अतः यत्कर्तृकस्य नाम मातृकर्तृकस्य अदर्शनं, नाम माता मां न पश्येत् इति कृष्णः व्यवधाने सति, नाम व्यवधाने स्थित्वा इच्छति। तदा यः मां न पश्येत् सः अपादानं भवति। अत्र माता मां न पश्येत् इति कृष्णः इच्छति, अतः मातृशब्दस्य अपादानसंज्ञा भवति इति इदानीम् अनेन सूत्रेण उच्यते। तदेव
विवरणे चित्रं प्रदर्श्य आदौ उक्तवान्, यतोहि सुलभतया अवगम्येत इति हेतोः। व्यवधाने सति, तत्र व्यवधान किं? स्तम्भः, अतः व्यवधानमस्ति। यत्कर्तृकस्य मातृकर्तृकस्य आत्मनः नाम कृष्णस्य दर्शनस्य अभावं, नाम माता मां न पश्येत्, तस्य वाक्यस्यैव अयमर्थः। यत्कर्तृकस्य आत्मनः दर्शनस्य अभावः इत्युक्ते माता मां न पश्येत् इति इच्छति। कः? कृष्णः। तदा यत्कर्तृकस्य तत्कर्तृकम् अपादानं भवति इति तात्पर्यम्। मातृकर्तृकदर्शनस्य अभावम् इच्छति कृष्णः, माता मां न पश्येत् इति कृष्णः इच्छति। तदा मातृशब्दस्य अपादानसंज्ञा भवति अपादाने पंचमी। अतः मातुः निलीयते कृष्णः इति तदेव अत्र पश्यन्तु। तत्र सूत्रे अंतर्धौ येनादर्शनम् इच्छति इति अस्ति। अंतर्धिः इत्युक्ते अंतर्धानं व्यवधानम् इत्यर्थः। अंतर्धौ येन अदर्शनम् इच्छति इति सूत्रे 4 पदानि सन्ति। अदर्शनम् इत्युक्ते न दर्शनम् अदर्शनं, दर्शनं न भवेत् नाम न पश्येत् इति। येन अदर्शनम् इति येन इति कर्तरि तृतीया अस्ति। येन अदर्शनं नाम यत्कर्तृक दर्शनाभावः, यत्कर्तृकस्य आत्मनः कर्तुः नाम अस्मिन् वाक्ये कर्ता कृष्णः, परन्तु यस्य दर्शनं न भवेत् इति इच्छामः तत्कर्तृकस्य दर्शनस्य अभावः भवेत्, मातृकर्तृकस्य दर्शनस्य अभावः भवेत्। तदा यस्य अभावं दर्शनस्य अभावम् इच्छामः तस्य अपादानसंज्ञा भवति अपादाने पंचमी। अतः मातुः निलीयते कृष्णः इति भवति। निलीयते कृष्णः, यत्कर्तृकस्य दर्शनस्य अभावः इत्यत्र यः कर्ता न पश्येत् सः कर्ता अस्मिन् वाक्ये माता। अतः मातृशब्दस्य अनेन सूत्रेण अपादानसंज्ञा भवति अपादाने पंचमी इत्यर्थः। एवमेव कृष्णः मातुः निलीयते इति यद् उदाहरणमुक्तं तस्य विवरणं माता मां न पश्येत् इति तस्य आशयः। अत्र माता कर्त्री वर्तते, मातृकर्तृकं दर्शनं तस्य अभावम् इच्छति कृष्णः इति तात्पर्यम्। आत्मा आत्मनः दर्शनस्य इति उक्तं खलु, अत्र आत्मा कः इत्युक्ते अत्र कृष्णः। आत्मनः दर्शनाभावः नाम मम दर्शनं माता न कुर्यात्, मां माता न पश्येत् इति तात्पर्यम्। अत्र इच्छति कर्ता, निलीयते नाम गुप्तः भवितुम् इच्छति, तर्हि मां न पश्येत् इति इच्छति, अतः इच्छति कर्ता कृष्णः। निलीयते इति नि उपसर्गः लीङ् श्लेषणे इति धातुः दिवादिगणे वर्तते। दीव्यति, विद्यते, शक्यते इत्यादिवत् अयं धातुः अपि दिवादिगणे चतुर्थगणे वर्तते। अतः निलीयते इति कर्तरि प्रयोगः न तु कर्मणि। निलीयते, निलीयेते, निलीयन्ते इति वर्तमाने लट्लकारे इदं क्रियापदमस्ति। एवमेव कानिचन उदाहरणानि। रमेशः उपाध्यायात् अन्तर्धत्ते। कक्षायां वयं पश्यामः माम् अध्यापकः प्रश्नं पृच्छेत् इति हेतोः तत्रैव छात्रस्य पृष्ठभागे सः अन्तर्धानं करोति नाम व्यवधानं करोति, तत्रैव निलीयते। महेशः उपाध्यायात् निलीयते। नेता जनेभ्यः निलीयते। निर्वाचनानन्तरम् एलेक्षन् अनन्तरं नेतारः कुत्र दृश्यन्ते? जनाः मां ताडयेयुः, पश्येयुः अथवा प्रश्नं पृच्छेयुः, तदावश्यकम् एतदावश्यकम् इति पृच्छेयुः इति कृत्वा नेतारः अपि निलीयन्ते।
अधिकारी जनेभ्यः अन्तर्धत्ते, अधिकारी अपि जनाः मां तर्जयेयुः, ताडयेयुः अथवा किमपि वदेयुः इति कृत्वा जनानां पुरतः एव नागच्छति। एतादृशसन्दर्भे अस्य सूत्रस्य उपयोगं कर्तुं शक्नुमः इति तात्पर्यम्। अवगतं वा? सूत्रस्य अर्थः ज्ञातः? आं महोदय। अन्तर्धौ इत्युक्ते अन्तर्धानम्, अन्तर्धौ इत्युक्ते क्षिपाना इति हिन्द्याम् उच्यते। हैड् इति इत्यर्थः वा महोदय? हैड् हैड् इति सत्यम्। हैड् इत्युक्ते अदर्शनम् इत्युक्ते अपि तदेव सत्यम्। अदर्शनं तदेव, निलीयते इत्यस्य तदेव अदर्शनम्, अदर्शनम् इच्छति इत्यस्य निलीयते इति तात्पर्यम्। अन्तर्धौ येन व्यवधाने डिस्टर्बेन्स् नाम व्यवधानं मध्ये किमपि, इदानीं तत्र स्तम्भः, अन्तर्धौ इति विभक्ति अन्तर्धिः इति पुल्लिङ्गशब्दः, इकारान्तपुल्लिङ्गः। अन्तर्धानं नाम सन्न्यासी अन्तर्धानं भवति इति तत्र अन्तर्धत्ते इति तत्र भिन्नम्। अत्र अन्तर्धा व्यवधापुंसेत् अन्तर्धिरपवारणम् इति अमरः अस्ति, अमरकोशः। अत्र अन्तर्धानम् इत्युक्ते व्यवधानम् इत्यर्थः। सप्तमी भवति, सप्तमी भवति। अन्तर्धि इति पुल्लिङ्गे, इकारान्तपुल्लिङ्गः। कर्मण्यधिकरणे च इति सूत्रेण धा धातोः किप् प्रत्यये अन्तर्धिः इति शब्दः निष्पद्यते। अन्तःशब्दस्य अंकिविधि कार्येषु उपसर्गत्वं वाच्यमिति वर्तते। नाम अन्तर्धि, अन्तः, अन्तर् इति वस्तुतः अव्ययम्। तत्र अन्तर् इति उपसर्गः नास्ति, तथापि यदा किप् प्रत्ययः विधीयते तस्मिन् सन्दर्भे तस्य उपसर्गत्वं वक्तव्यम् इति वार्तिकमस्ति। तेन नियमेन अन्तर् इति उपसर्गत्व कार्यं प्राप्नोति। धा इति धातुः किप् प्रत्यये धिः इति भवति। सन्धिः, प्रधिः, जलधिः, अन्तर्धिः, एवं रूपेण धिः धिः इति ये शब्दाः आयान्ति ते पुल्लिङ्गे। अन्तर्धौ इत्युक्ते अन्तर्धिः, अन्तर्धि, अन्तर्धयः, हरिः, हरि, हरयः, हरौ, अन्तर्धौ इति तात्पर्यम्। धन्यवादः। निलीयते इति कर्तरिप्रयोगः। कर्तरिप्रयोगः लिङ् श्लेषणे इति धातुः दिवादिगणे अस्ति। विद्यते इति अस्ति खलु, विद्यते, विद्यते, विद्येते, विद्यन्ते कर्तरि। तद्वत् निलीयते इत्यपि कर्तरि। अस्तु। कर्म अत्र नास्ति, अकर्मकः धातुः। अकर्मकः। विद्यते इतिवत्, विद्यते इत्यपि अकर्मकः, तद्वत् निलीयते इत्यपि अकर्मकः। अस्तु, धन्यवादः। समीचीनम्। अग्रे कोऽपि प्रश्नः अस्ति? तर्हि अग्रे दलप्रयोजनं वदामि वा? अन्तर्धौ किम् इति पृष्टं। सूत्रे अन्तर्धौ येन अदर्शनमिच्छति इति सूत्रे अन्तर्धौ इति पदं मास्तु, येन अदर्शनमिच्छति इति सूत्रं भवति। येन नाम यः कर्ता अदर्शनम् इच्छति तदा अपादानसंज्ञा भवति इति। देवदत्तः चोरान् द्रष्टुं न इच्छति, चोरान् न दिदृक्षते इति वर्तते। तत्र चोरशब्दस्यापि अपादानत्वं स्यात्। यतोहि सूत्रस्य कः अर्थः?
ये यत्कर्तृकस्य दर्शनस्य अभावम् इच्छति तावदेव। व्यवधानमिति नास्ति। चोरः कश्चित् पुरतः एव अस्ति, तत्र चोरान् द्रष्टुं न इच्छति, तस्मिन् सन्दर्भे चोरशब्दस्य अनेन सूत्रेण अपादानत्वं स्यात्। यतोहि अन्तर्धौ इति पदं नास्ति। चोरास्तु इदानीं पुरतः एव सन्ति, पुरतः एव गच्छन्तः सन्ति अथवा वर्तन्ते, दृश्यन्ते, तदा अपादानत्वं न भवेत्। तन्निमित्तम् अन्तर्धौ इति उक्तम्। चोरान् द्रष्टुं न इच्छति, चोरास्तावत् पुरतः एव सन्ति, व्यवधानं किमपि नास्ति, अतः चोरशब्दस्यापि अपादानत्वं स्यात् यदि अन्तर्धौ इति पदं न स्यात्। अन्तर्धौ इति पदं यदि वर्तते तर्हि अत्र व्यवधानमेव नास्ति, यतोहि चोराः पुरतः एव सन्ति, अतः अन्तर्धौ इति आवश्यकम्। व्यवधानम् अस्ति चेदेव अनेन सूत्रेण यत्कर्तृकस्य आत्मनः दर्शनस्य अभावम् इच्छति तत्कर्तृकस्य अथवा तस्य कर्तुः अपादानसंज्ञा भवति। अत्र अन्तर्धानं नास्ति, व्यवधानं नास्ति, तदेव कारणं मुख्यम्। अतः अन्तर्धौ इति आवश्यकम्, अन्यथा चोरान् न दिदृक्ष्यते इति वाक्ये चोरशब्दस्यापि अपादानत्वं स्यात् इति आशयः। द्वितीयमस्ति दलप्रयोजनम्। इच्छति ग्रहणं किम्? अन्तर्धौ येनादर्शनमिच्छति, इच्छति इति वर्तते। इच्छति ग्रहणं किम्? अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात्। इच्छति ग्रहणम्। इदानीं माता मां न पश्येत् इति सः इच्छति, कदाचित् पश्यति चेत् न भवति वा इति चेत् भवति। अदर्शनेच्छायां सत्यां नाम न पश्येत् इति इच्छा तु वर्तते, माता मां न पश्येत् इति इच्छा तु वर्तते, कदाचित् पश्यति चेत् किं कुर्मः? अनेन अपादानं न भवति वा इति चेत् भवति इति तात्पर्यम्। उदाहरणम् अन्यदेकं दत्तं। यज्ञदत्तः देवदत्तात् निलीयते, नाम देवदत्तः मां न पश्येत् इति यज्ञदत्तः इच्छति। यज्ञदत्तः किम् इच्छति इत्युक्ते देवदत्तः मां न पश्येत्, यथा तत्र माता मां न पश्येत् तद्वत् अत्र देवदत्तः मां न पश्येत् इति कः इच्छति? यज्ञदत्तः। परन्तु देवदत्तः अवश्यं पश्यति, देवदत्तः पश्यति, माता पश्यति, तथापि अनेन सूत्रेण अपादानसंज्ञा भवेत् इति हेतोः इच्छति ग्रहणम् उक्तम्। इच्छति इत्युक्ते सः इच्छति, परन्तु तथैव भवति इति कुत्र नियमः? माता मां न पश्येत् इति कृष्णः इच्छति, परं माता आगत्य दृष्टवती, तर्हि किं कर्तुं शक्यते? अपादानत्वं न भवति वा इति चेत् भवति, भवेत्। तन्निमित्तम् अत्र इच्छति ग्रहणम् उक्तम्। इच्छति इत्युक्ते सः इच्छति, परन्तु न भवति चेत् किं कुर्मः? तदापि अपादानत्वं भवेत् इति हेतोः सूत्रे इच्छति ग्रहणं कृतम्। नाम कृष्णः मातुः निलीयते इति वाक्ये माता न पश्येत् इति सः इच्छति कृष्णः, माता दृष्टवती, अत्रैव कृष्णः स्तम्भस्य पृष्ठभागे वर्तते इति माता जानाति चेत् अवश्यं पश्यति, तर्हि किं कुर्मः? तदा अपादानत्वं न भवति वा इति चेत् अवश्यं भवति इति तात्पर्यम्। एवञ्च सूत्रे अन्तर्धौ इत्यपि आवश्यकम्, इच्छति इत्यपि आवश्यकम् इति तात्पर्यम्। अत्र निलीयते, मातुः कृष्णः निलीयते, तत्र अन्तर्ध और डिस्टर्बेन्स् अस्ति इति वयं कथं जानीमः? न, यदा वर्तते तदा एव प्रवर्तते एतत् सूत्रम्। यदा डिस्टर्बेन्स् भवति, यदा व्यवधानं भवति, तदा एव एतत् सूत्रं प्रवर्तते।
व्यवधानम् अस्ति चेदपि यदि माता पश्यति तदा किमपि कर्तुं न शक्यते, परन्तु व्यवधानं तु भवेत्। व्यवधानं न भवति चेत् यथा इदानीं चोरान् न दिदृक्ष्यते इति वर्तते खलु, तद्वत् कर्मसंज्ञायो भवति। अस्तु, यज्ञदत्तः वाक्ये अपि अवधानम् अस्ति, अवधानमस्ति, अवश्यम् अवधानमस्ति, परन्तु सः देवदत्तः दृष्टवान्। तद् पश्यन्तु, देवदत्तः मां न पश्येदिति यज्ञदत्तः इच्छति स्म, परन्तु देवदत्तः अकस्मात् यज्ञदत्तं दृष्टवान्। नाम व्यवधानमस्ति तत्र। कदाचित् वयं मार्गे गच्छामः, बहवः जनाः पुरतः भवन्ति, तर्हि यज्ञदत्तः कुत्र अस्ति इति न ज्ञायते, अथवा देवदत्तो यः कश्चित् कुत्र अस्ति इति न ज्ञायते, व्यवधानमस्ति खलु। अनन्तरं किञ्चित् अग्रे गतवान्, दृष्टवान्, तर्हि किं कर्तुं शक्यते? व्यवधानम् आसीत् परन्तु इदानीं दृष्टवान्, व्यवधानं तु अस्ति एव परन्तु दृष्टवान्, तदापि अनेन सूत्रेण अपादानत्वं भवेत्। डिस्टर्बेन्स् नाम व्यवधानम् इति तु अवश्यं भवेत्। व्यवधानम् अस्ति चेदपि यदि पश्यति तदापि अनेन कर्म अपादानसंज्ञा भवति। पश्यति वा न पश्यति, सत्यं द्वयमपि अवश्यम्। अस्तु, धन्यवादः। सत्यं सत्यं महोदय, मिलीयते इति धातोः व्यवधानं अन्तर्भूतः वा धातोः अर्थे? मिलीयते इति धात्वर्थे व्यवधानम् अन्तर्भूतः वा? व्यवधान अर्थं सत्यम्। अहं मिलीयते इति धातुः प्रयोगं चेत् तत् सन्दर्भे मिलीयते इति धातु प्रयोगवशात् अन्तर्धानम् अस्ति इति, अन्तर्धानं भवति इति प्रकटनं करोति वा सः धातु? हाँ, तत्र अहं निलीये इति सत्यम्। अहं निलीये इति यदि इच्छति, नाम कृष्णः निलीये, व्यवधानं भवेदिति नियमः नास्ति। नाम निलीयते इति पदप्रयोगमात्रेण व्यवधानं भवेदिति नास्ति। नाम अदर्शनमिच्छति इति उक्तं खलु, अदर्शनमिच्छति इति प्रयुक्तम्। अतः निलीयते इत्यत्र व्यवधानम् अवश्यम् अस्ति इति धातोः अर्थः न भवति। व्यवधानम् अस्ति चेत् अनेन सूत्रेण अपादानं भवति इति अर्थः। व्यवधानम् अस्ति चेदपि पश्यति न पश्यति इति पुनः तत्र इच्छानुसारं, तत्र सन्दर्भानुसारम्। अतः निलीयते इति क्रियापदेन व्यवधानं कंपल्सरी इति अर्थः न भासते। अस्तु महोदय, इति क्रियापदे केवलं दर्शनमेव न इच्छामि। तावदेव सत्यं, तावदेव। व्यवधानरूपार्थः इति पृथगेव, अत एव व्यवधाने इति पुनः पृथक् पदमस्ति। व्यवधाने सति दर्शनस्य भावाभावः, तादृश अर्थः क्रियापदेन बोध्यते। अस्तु महोदय, धन्यवादः। समीचीनम्। अग्रे अग्रिमं सूत्रमस्ति, एतद् वयं पुनः अग्रिमकक्षायां पठामः। अतः अद्य वारणार्थानाम् ईप्सितः एवं अन्तर्धौ येनादर्शनमिच्छति इति सूत्रद्वयं सम्पन्नम्। एतादृश विशिष्ट संदर्भे एतयोः सूत्रयोः प्रयोगो भवति। अतः एकैकं पदमपि मुख्यमस्ति। एकैकं पदं यदि न स्यात् तर्हि
अनेन सूत्रेण अथवा एताभ्याम् अपादानत्वं न भवति। एतावत्पर्यन्तं ध्रुवोपाये अपादानम् इति सामान्यम् अपादानं, पुनः जुगुप्साविराम इत्यादिना विशिष्टसन्दर्भे, भीत्रार्थानाम् इति सूत्रेण विशिष्टधातोः प्रयोगे, पराजयरसोढः इत्यपि विशिष्टधातोः प्रयोगे, एवं अंतर्धौ येनादर्शनमिच्छति अथवा वारणार्थानाम् इत्यपि विशिष्टसन्दर्भे एव अपादानत्वं बोधयति। अतः एतानि विशिष्टसूत्राणि भवन्ति। सर्वाण्यपि अपादानसंज्ञाबोधकान्येव सन्ति इति तात्पर्यम्। ओके, समीचीनं। भवन्तः प्रश्नं पृच्छन्ति इत्युक्ते अवश्यम् अवगच्छन्ति, अवगन्तुं प्रयासं कुर्वन्ति, जिज्ञासन्ते। तेन नवीन तथ्यस्य तत्त्वस्य वा अवश्यम् अवगमनं भवति। अग्रे विशिष्य भवताम् इतोपि तीक्ष्णता नाम सूक्ष्मता इतोपि वर्धते अवश्यं। सः प्रयत्नः मया अवलोक्यते। तर्हि समीचीनम्। एवमेव प्रयासः भवेत्। अन्येपि ये मौनव्रतिनः सन्ति, मौनिनः सन्ति, तेपि अवश्यं मुखमुद्घाटयन्तु, पृच्छन्तु, जिज्ञासाम् उपस्थापयन्तु। सरलया भाषया एव सावधानेन वदामि। अतः कस्यापि नाम पूर्वं कारकप्रकरणं न अधीतं स्यात्, कारकं किम् इत्यपि न ज्ञातं स्यात्, कोऽपि वा भवतु अवश्यं प्रश्नं पृच्छतु, कापि वा भवतु प्रश्नं पृच्छतु। तेन इतोपि जिज्ञासा वर्धते, तस्मिन् विषये प्रवृत्तिर्भवति, नवीनं ज्ञानं प्राप्यते। तेन इतोपि अस्माकं चिन्तनशक्तिः अवश्यं वर्धते, स्मरणशक्तिः वर्धते, शब्दसङ्ग्रहः वर्धते। एवं बहुविधलाभाः सन्ति। अतः प्रश्नः अवश्यं प्रष्टव्यः। तेन स्पष्टता अपि भवति। यदि तूष्णीं भवामः तर्हि कदाचित् अन्यथापि वयं चिन्तयित्वा उपविशामः। कदाचित् एवमपि भवितुमर्हति, अस्य अर्थः एवमपि भवितुमर्हति इति स्वकीयचिन्तनेन, स्वकीय ऊहया एव, ऊहाप्रपञ्चे एव वयं भवामः। अतः यदि प्रश्नः मनसि आयाति तर्हि अवश्यं पृच्छन्तु। तदर्थम् अवसरः अस्ति एव। एकवारं नावगतं द्वितीयवारं पृच्छन्तु, द्वितीयवारं न अवगतं तृतीयवारं पृच्छन्तु। अवश्यं यथा भवन्तः अवगच्छेयुः तथा एव अहं वदामि। सर्वेपि अवगच्छन्ति इति अहं भावयामि। यदि अवगमनं न भवति तर्हि अवश्यं प्रष्टव्यं। तेनैव अहम् अवगन्तुं शक्नोमि। यतोहि प्रत्यक्षकक्षा नास्ति। प्रत्यक्षकक्षा चेत् मुखं दृष्ट्वा अहम् अवगन्तुं शक्नोमि। अनेन न अवगतम्, अनेन अवगतम्, अनेन किञ्चित् अवगतम्, अनेन किञ्चिदपि नावगतम्। एतत् सर्वं प्रत्यक्षकक्षायाम् अस्माभिः अवलोकयितुं शक्यते। परन्तु अत्र तु मायाजालमस्ति, अन्तर्जालमस्ति। सर्वेपि इदानीं वयं जवनिकातः पृष्ठभागे स्मः। केवलम् अहं पुरतः अस्मि, अहं नटन् अस्मि, भवन्तः प्रेक्षकाः सन्ति, लैट् आफ् कृतमस्ति। अतः के मां पश्यन्तः सन्ति इति अहं न जानामि। परन्तु भवतां प्रश्नकरणेन अहम् अवश्यं वक्तुं शक्नोमि। सम्यक्तया भवन्तः शृण्वन्तः सन्ति। अतः अत्र उद्घाट्य आपणादिकं न गतवन्तः इति अहं भावयामि। अत्रैव सन्ति इति सन्तोषः। अतः अस्मिन् सन्दर्भे एतावदेव। पुनः
कक्षायां वयं मिलामः। अत्र गतपर्याये रेकार्डिङ्ग् कृतं तदा नेट्वर्क् समस्या अपि किञ्चित् आसीत्, परन्तु तत् कुत्र सेव् करणीयं कुत्र सेव् भवति इत्येव अहं न ज्ञातवान्। तत् रेकार्डिङ्ग् नाभवत्। इदानीम् अद्यापि मम सा एव समस्या अस्ति, कुत्र सेव् भवति इति अस्मिन् नाम गूगल् मीट् मध्ये सम्यक्तया न ज्ञायते। ओके, स्टाप् रेकार्डिङ्ग् इति अस्ति, सम्यक्। गूगल ड्राइव मध्ये कारकम् इति फोल्डर अस्ति। प्रथमपत्रस्य ध्वनिमुद्राणि